चामुण्डायै नमः। ॐ महाकाल्यै नमः। ॐ महालक्ष्म्यै नमः। ॐ सिद्धलक्ष्म्यै नमः। ॐ मोक्षलक्ष्म्यै नमः। ॐ ज्ञानलक्ष्म्यै नमः। ॐ अन्नलक्ष्म्यै नमः। ॐ आनन्दलक्ष्म्यै नमः। ॐ क्रियालक्ष्म्यै नमः। ॐ सकलसाम्राज्यलक्ष्म्यै नमः। ॐ नवदुर्गायै नमः। ॐ ब्रह्मविष्णु शिवात्मिकायै नमः। ॐ त्रिकालज्ञान सम्पन्नायै नमः। ॐ भुवनेश्वर्यै नमः। ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ विष्णवे नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ दामोदराय नमः। ॐ सङ्कर्षणाय नमः। ॐ वासुदेवाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अनिरुद्धाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ अधोक्षजाय नमः। ॐ नारसिंहाय नमः। ॐ अच्युताय नमः। ॐ जनार्दनाय नमः। उपेन्द्राय नमः। हरये नमः। श्रीकृष्णाय नमः। चौडेश्वरी देव्यै नमः। सपरिवार समेत श्रीरामचन्द्रस्वामिने नमः। नाम पूजां समर्पयामि। ॐ यत्पुरुषं यददुः कपिधाव्यकल्पयन् मुखं किमस्य कौ बाहु कामूरूपादा उच्येते। दिव्य धूपमाग्रापयामि। ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत। दीपं दर्शयामि। धूपदीपानन्तरम् आचमनीयं समर्पयामि। नैवेद्यार्थे ॐ विश्वामित्र ऋषिः सविता देवता गायत्री छन्दः नैवेद्यप्रोक्षणे विनियोगः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं त्वत्तेन परिषिञ्चामि। अमृतमस्तु अमृतोपस्तरणमसि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। इष्टदेवता चौडेश्वरी देव्यै नमः। पुरतस्थापित सपादभक्ष కదలీఫలనైవేద్యం నివేదయామి. 5 సార్లు నీళ్ళు వదిలేయండి. మధ్యే మధ్యే అమృతపానీయం సమర్పయామి. ఉత్తరాపోషణం సమర్పయామి. హస్తప్రక్షాళనం సమర్పయామి. పాదప్రక్షాళనం సమర్పయామి. పునరాచమనీయం సమర్పయామి. పూగీఫల తాంబూలం సమర్పయామి. తాంబూలం నీళ్ళు వేయండి. పూగీఫల తాంబూలం సమర్పయామి. హిరణ్యగర్భాయ నమః. సువర్ణపుష్ప దక్షిణాం సమర్పయామి. సర్వోపచార పూజాం సమర్పయామి. అక్కడ బయటికి వెళ్ళేసి కొట్టుకోండి. ఫుల్ బయటికి వెళ్ళాలి.